दाबालरूपायम्पि विघ्नाद्रिहन्त्रि महादन्ति वक्त्रायम्पि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कायम्पि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यम् चिदेका षडास्या हृदि द्योतते मे मुखान्निस्सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहम् महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा संनिधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धेस्तरङ्गालयं यान्ति तुङ्गास्तथैवापदः सन्निधौ सेवतां मे इतीवोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम् गिरौ मन्निवासे नरायेऽधिरूढास्तदा पर्वते राजते ते अधिरूढः इतीव ब्रुवन् गन्धशैलाधिरूढः स देवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहं तम् लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसंच्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणध्वंसके मञ्जुले हत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणीमेखला शोभमाना लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमाना पुलिन्देशकन्या घना भोगतुङ्गास्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृतण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्त्राणशौण्डां सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदः षण्भृगाङ्का यदि स्युः समुद्यन्त एव स्थिताश्चेत्समन्ता सदा पूर्णबिम्बः कलङ्कैश्च हीनास्तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्चकटाक्षावलीभृङ्गसम्भोज्ज्वलानि सुधास्यन्
दाबालरूपायन्पि विघ्नाद्रिहन्त्रि महादन्ति वक्त्रायम्पि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कायम्पि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यम् चिदेका षडास्या हृदि द्योतते मे मुखानि सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहम् महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा संनिधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धेस्तरङ्गालयं यान्ति तुङ्गास्तथैवापदः सन्निधौ सेवतां मे इति वोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम् गिरौ मन्निवासेन रायेऽधिरूढास्तदा पर्वते राजते ते अधिरूढः इतीव ब्रुवन् गन्धशैलाधिरूढः स देवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहं तम् लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसंच्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणध्वंसके मञ्जुले हत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणीमेखला शोभमाना लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमाना पुलिन्देशकन्या घना भोगतुङ्गास्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृतण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्त्राणशौण्डां सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदः षण्पृगाङ्कायदि स्युः समुद्यन्त एव स्थिताश्चेत्समन्ता सदा पूर्णबिम्बः कलङ्कैश्च हीनास्तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्चकटाक्षावलीभृङ्गसंघोज्ज्वलानि सुधास्यन्
दाबालरूपायम्पि विघ्नाद्रिहन्त्रि महादन्ति वक्त्रायम्पि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कायम्पि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यम् चिदेका षडास्या हृदि द्योतते मे मुखानि सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहम् महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा संनिधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धेस्तरङ्गालयं यान्ति तुङ्गास्तथैवापदः सन्निधौ सेवतां मे इतीवोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम् गिरौ मन्निवासेन रायेऽधिरूढास्तदा पर्वते राजते ते अधिरूढः इतीव ब्रुवन् गन्धशैलाधिरूढः स देवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहं तम् लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसंच्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणध्वंसके मञ्जुले हत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणीमेखला शोभमाना लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमाना पुलिन्देशकन्या घना भोगतुङ्गास्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृतण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणशौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदः षण्भृगाङ्का यदि स्युः समुद्यन्त एव स्थिताश्चेत्समन्ता सदा पूर्णबिम्बः कलङ्कैश्च हीनास्तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्चकटाक्षावलीभृङ्गसम्भोज्ज्वलानि सुधास्यन्दिबि
दाबालरूपायम्पि विघ्नाद्रिहन्त्रि महादन्ति वक्त्रायम्पि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कायम्पि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यम् चिदेका षडास्या हृदि द्योतते मे मुखानि सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहम् महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा संनिधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धेस्तरङ्गालयं यान्ति तुङ्गास्तथैवापदः सन्निधौ सेवतां मे इतीवोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम् गिरौ मन्निवासे नरायेऽधिरूढास्तदा पर्वते राजते ते अधिरूढः इतीव ब्रुवन् गन्धशैलाधिरूढः स देवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहं तम् लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसंच्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणध्वंसके मञ्जुले हत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणीमेखलाशोभमाना लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमाना पुलिन्देशकन्या घना भोगतुङ्गास्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृतण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्त्राणशौण्डां सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदः षण्भृगाङ्का यदि स्युः समुद्यन्त एव स्थिताश्चेत्समन्ता सदा पूर्णबिम्बः कलङ्कैश्च हीनास्तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्चकटाक्षावलीभृङ्गसम्भोज्ज्वलानि सुधास्यन्दिभिः
दाबालरूपायम्पि विघ्नाद्रिहन्त्रि महादन्ति वक्त्रायम्पि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कायम्पि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यम् चिदेका षडास्या हृदि द्योतते मे मुखानि सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहम् महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा संनिधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धेस्तरङ्गालयं यान्ति तुङ्गास्तथैवापदः सन्निधौ सेवतां मे इति वोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम् गिरौ मन्निवासे नरायेऽधिरूढास्तदा पर्वते राजते ते अधिरूढाः इतीव ब्रुवन् गन्धशैलाधिरूढः स देवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहं तम् लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसंच्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणध्वंसके मञ्जुले हत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणीमेखला शोभमाना लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमाना पुलिन्देशकन्या घना भोगतुङ्गास्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृतण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्त्राणशौण्डां सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदः षण्पृगाङ्का यदि स्युः समुद्यन्त एव स्थिताश्चेत्समन्ता सदा पूर्णबिम्बः कलङ्कैश्च हीनास्तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्चकटाक्षावली भृङ्गसम्भोज्ज्वलानि सुधास्यन् दिवि
दाबालरूपायन्पि विघ्नाद्रिहन्त्रि महादन्ति वक्त्रायम्पि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कायम्पि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यम् चिदेका षडास्या हृदि द्योतते मे मुखानि सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहम् महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा संनिधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धेस्तरङ्गालयं यान्ति तुङ्गास्तथैवापदः सन्निधौ सेवतां मे इतीवोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम् गिरौ मन्निवासेन रायेऽधिरूढास्तदा पर्वते राजते ते अधिरूढः इतीव ब्रुवन् गन्धशैलाधिरूढः स देवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहं तम् लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसंच्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणध्वंसके मञ्जुले हत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणीमेखला शोभमाना लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमाना पुलिन्देशकन्या घना भोगतुङ्गास्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृतण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्त्राणशौण्डां सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदः षण्पृगाङ्का यदि स्युः समुद्यन्त एव स्थिताश्चेत्समन्ता सदा पूर्णबिम्बः कलङ्कैश्च हीनास्तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्चकटाक्षावलीभृङ्गसम्भोज्ज्वलानि सुधास्यन् दिवि
दाबालरूपायन्पि विघ्नाद्रिहन्त्रि महादन्ति वक्त्रायम्पि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कायम्पि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यम् चिदेका षडास्या हृदि द्योतते मे मुखानि सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहम् महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा संनिधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धेस्तरङ्गालयं यान्ति तुङ्गास्तथैवापदः सन्निधौ सेवतां मे इति वोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम् गिरौ मन्निवासेन रायेऽधिरूढास्तदा पर्वते राजते ते अधिरूढः इतीव ब्रुवन् गन्धशैलाधिरूढः स देवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहं तम् लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसंच्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणध्वंसके मञ्जुले हत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणीमेखला शोभमाना लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमाना पुलिन्देशकन्या घना भोगतुङ्गास्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृतण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्त्राणशौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदः षण्पृगाङ्का यदि स्युः समुद्यन्त एव स्थिताश्चेत्समन्ता सदा पूर्णबिम्बः कलङ्कैश्च हीनास्तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्चकटाक्षावलीभृङ्गसम्भोज्ज्वलानि सुधास्यन्
दाबालरूपायन्पि विघ्नाद्रिहन्त्रि महादन्ति वक्त्रायम्पि पञ्चास्यमान्या विधीन्द्रादिमृग्या गणेशाभिधामे विधत्तां श्रियं कायम्पि कल्याणमूर्तिः न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यम् चिदेका षडास्या हृदि द्योतते मे मुखानि सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहम् महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा संनिधानं गता मानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे यास्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धेस्तरङ्गालयं यान्ति तुङ्गास्तथैवापदः सन्निधौ सेवतां मे इति वोर्मि पङ्क्तिर्नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तम् गिरौ मन्निवासेन रायेऽधिरूढास्तदा पर्वते राजते ते अधिरूढः इतीव ब्रुवन् गन्धशैलाधिरूढः स देवो मुदे मे सदा षण्मुखोऽस्तु महाम्भोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहं तम् लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसंच्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम् रणध्वंसके मञ्जुले हत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे सुवर्णाभदिव्याम्बरैर्भासमानां क्वणत्किङ्किणीमेखला शोभमाना लसद्धेमपट्टेन विद्योतमानां कटिं भावये स्कन्दते दीप्यमाना पुलिन्देशकन्या घना भोगतुङ्गास्तनालिङ्गनासक्तकाश्मीररागम् नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वदा सानुरागम् विधौ क्लुप्तदण्डान् स्वलीलाधृतण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्डान् हतेन्द्रारिषण्डान् जगत्राणशौण्डां सदा ते प्रचण्डान् श्रये बाहुदण्डान् सदा शारदः षण्भृगाङ्का यदि स्युः समुद्यन्त एव स्थिताश्चेत्समन्ता सदा पूर्णबिम्बः कलङ्कैश्च हीनास्तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैः सहंसानि चञ्चकटाक्षावलीभृङ्गसम्भोज्ज्वलानि सुधास्यन्